नमस्ते। उत्सवान् सर्वत्र सदा कुर्मः। जनेषु उत्साहं जनयामः। कवित्वानि लिखामः, गीतानि लिखामः। संक्रान्तेः वैशिष्ट्यं सदा वदामः। संक्रान्तेः वैशिष्ट्यं सदा वदामः। वेदान् श्रावयामः, गीतानि गायामः। भगवद्गीतायाः पारायणं कुर्मः। रामायणश्लोकान् भक्त्या पठामः। रामराज्यं सर्वत्र आनयामः। रामराज्यं सर्वत्र आनयामः। मातरि संक्रान्तिं पश्यामः, पितरि संक्रान्तिं पश्यामः, गुरो संक्रान्तिं पश्यामः। जनेषु नवचैतन्यं जनयामः। जनेषु नवचैतन्यं जनयामः। जने जने संक्रान्तिं पश्यामः, गृहे गृहे संक्रान्तिं पश्यामः। राज्ये राष्ट्रे संक्रान्तिं पश्यामः। जनेषु नवचैतन्यं जनयामः। जनेषु नवचैतन्यं जनयामः। न बिभीमः न भाययामः, न बिभीमः न भाययामः। न तर्जयामः न भर्त्सयामः, न तर्जयामः न भर्त्सयामः। न निन्दामः न आरोपयामः, न निन्दामः न आरोपयामः। जनेषु नवचैतन्यम् आनयामः। जनेषु नवचैतन्यम् आनयामः। प्रकृतौ संक्रान्तिं पश्यामः, प्रकृतौ संक्रान्तिं पश्यामः। मार्गे मार्गे संक्रान्तिं पश्यामः, मार्गे मार्गे संक्रान्तिं पश्यामः। वीथो वीथो संक्रान्तिं पश्यामः, वीथो वीथो संक्रान्तिं पश्यामः। जनहृदयेषु नवचैतन्यम् आनयामः। जनहृदयेषु नवचैतन्यम् आनयामः। हृदये हृदये पश्यामः संक्रान्तिं, हृदये हृदये पश्यामः संक्रान्तिं। मनसि मनसि पश्यामः संक्रान्तिं, वाचि वाचि पश्यामः संक्रान्तिं। जनेषु नवचैतन्यम् आनयामः। जनेषु नवचैतन्यम् आनयामः। आलस्यं त्यजामः, अलसत्वं त्यजामः। आलस्यं त्यजामः, अलसत्वं त्यजामः। यज्ञान् कुर्मः, यागान् कुर्मः। यज्ञान् कुर्मः, यागान् कुर्मः। पूजाकर्माणि आचरामः, देवं पूजामः। पूजाकर्माणि आचरामः, देवं पूजामः। जनेषु नवचैतन्यं सदा जनयामः। जनेषु नवचैतन्यं सदा जनयामः। नीरसत्वं लोलुपत्वं निर्दयत्वं, नीरसत्वं लोलुपत्वं निर्दयत्वं। निराशाः निस्पृहाः, निराशाः निस्पृहाः। निर्गुणान् विसृजामः, निर्गुणान् विसृजामः। नकारचिन्तनं परदूषणं त्यजामः, नकारचिन्तनं परदूषणं त्यजामः। जनेषु नवचैतन्यं सदा पूरयामः। जनेषु नवचैतन्यं सदा पूरयामः। आकाशं दर्शयामः, आकाशं दर्शयामः। पतङ्गीन् उड्डयामः, पतङ्गीन् उड्डयामः। उत्साहेन भवामः, उत्साहेन भवामः। जनेषु उत्साहं पूरयामः। जनेषु उत्साहं पूरयामः। परदूषणं त्यजामः, परदूषणं त्यजामः। परनिन्दां न वहामः, परनिन्दां न वहामः। आत्मस्तुतिं विसृजामः, आत्मस्तुतिं विसृजामः। जनेषु नवोत्साहं जनयामः। जनेषु नवोत्साहं जनयामः। जनेषु नवोत्साहं जनयामः। अखंड संस्कृत भारतं जातीय दलं फोन पे नंबर 98849674 1892। धन्यवादः। नमस्ते।